अथ मन्त्रपुष्पाञ्जलिः। रक्तैः श्वेतैश्च पीतैर्नयनसुखकरैः पाटलैर्नैकवर्णैः कुन्दैरामोदराजैः सुविकसितदलैश्चन्द्रशुभ्रैः सुरम्यैः युक्तो यः सेवतीभिः युक्तो यः सेवतीभिः सुरभितबकुलैर्मल्लिकामालतीभिः पुष्पाणामञ्जलिस्ते सुरचितसरसो दीयते भक्तिभव्य पुष्पाणामञ्जलिस्ते सुरचितसरसो दीयते भक्तिभव्य दीयते भक्तिभव्य। ॐ सहजानन्दाय विद्महे सहाक्षराय धीमहि तन्नो हरिः प्रचोदयात्। ॐ श्री अक्षरपुरुषोत्तमाय भक्तमण्डलसहिताय इमं मन्त्रपुष्पाञ्जलिं समर्पयामि।